শ্রী পরমাত্মনে নমঃ। শ্রীমদ্ভগবদ্গীতা অথ সপ্তদশোऽধ্যায়ः। অর্জুন উবাচ ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहोरजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसीश्चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यश्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षो रक्षांसि राजसाः प्रेतं भूतगणाश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहंकारसंयुक्ता कामरागबलान्विताः कर्षन्तः शरीरस्थं भूतग्राममचेतसः माञ्चैवान्त शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारोऽस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपो तथा दानं तेषां भेदमिमं शृणु। आयुष्सत्त्वबलारोग्यो सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरारिद्र्या आहारा सात्विको प्रियाः कट्वम्रलवणात्युष्णो तीक्ष्णो रुक्षो विदाहिनः आहारा राजसस्येष्टा दुःखशोकामयोप्रदाः यातायामङ्गतरसं पूतिपरिषितं च यत् उच्छिष्टोऽपि चामेध्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यो वेत्ति मनुः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थविच्चैव यत् युज्यते भरतश्रेष्ठ तय्यज्ञो विद्धि राजसम्। विधिहीनमशिष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्ष्यते। देवद्विजगुरुप्राज्ञो पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्विकरो वाक्यं सत्यं प्रियहितं च यत् स्वाध्याभ्यासनं चैव वाङ्मयं तप उच्यते। मनःप्रसादसौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। श्रद्धया परया तप्तं तापस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तो सात्विकं परिचक्ष्यते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवं। मूढग्राह्येनात्मनो यत् पीडया क्रियते तपः परोस्योत्सादनार्थौ वा तत्तामसमुदाहृतं। दातव्यमिति यद्दानं
दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मितं यत्तोत्पत्त्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मितम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदारितम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणस्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्यो यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनुविसन्धाय फलयज्ञतपक्रियाः दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदिते तत्प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पाठयुज्यते यज्ञे तपसि दाने च स्थिति सदिति चोच्यते कर्मश्चैव तदर्थीयं सदितेवाभिधीयते अश्रद्धया हतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्यो नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे शुद्धात्रविभागयोगो नाम सप्तदशोऽध्यायः। हरये नमः हरये नमः हरये नमः। ॐ यदक्षरं प्रीहृष्टं मात्राहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादात् जनार्दन। ॐ शान्ति शान्ति शान्ति।